श्रीमद्भागवतं पञ्चमस्कन्धः अथ प्रथमोऽध्यायः 14 श्लोकः। यत्वाचितन्त्यां गुणकर्मतामभिकेषु दुस्तरैर्वत्सवयं सुयोजिताः सर्वे वहामो बलिभीश्वराय प्रोधानशीवद्विपदे च दुष्पतः ईशाभिसृष्टं ह्यवरुन्धमे महेन्द्र दुःखं सुखं वा गुणकर्मसङ्गात् आस्ताय यददन्युदक्तादक चक्षुष्मदान्ता इव नीयमानाः मुक्तो विदावद् बिभ्रूयात् स्वदेक मारप्तम् असन्नन्नपि मानशून्यक यदानुभूतं प्रदियादनिद्रक किन्वन्यदेकाय गुणानवृङ्क्ते भयं प्रमत्तस्य वनेष्वभिष्यात् यदः स आस्ते शकषट्सपत्नक जितेन्द्रियस् आत्मरथेर्बुधस्य गृहाश्रमः किं न करोत्यवत्यम् यः षट्सपत्नाद् विजिकीषमाणो गृहेषु निर्विश्य यदेत पूर्वम् अत्येते दुर्गासितवूर्जितारिन् क्षीणेषु कामन् विजतेद्विभश्चेत् तं त्वप्त नाभाङ्घ्रिसरोजकोश दुर्गासितो निर्जितषट्सपत्नक पुंक्ष्वेकभोगान् पुरुषादिदिष्टान् विमुक्तशङ्ग प्रकृतिं भजस्व। श्रीसुकोवाच इति सम् अभिगितो महाभागवतो भगवतः त्रिभुवन पुरोर्गो अनुशासनम् आत्मनो लघु दयावनदशिरोधरो आडमिति सबहुमानमुवाक भगवानपि मनुना आयधावत् पकल्पितापचिते प्रियव्रता नारदयोरविषमम् अभिशमीक्षमानयोः आत्मसमस्तानम् अंगमनसं क्षयमव्यवकृतं प्रियवर्तयन्नगमत् मनुरपि परेणैवं प्रतिशन्दित मनोरथ शुरर्षिवरानुमतेन आत्मजम् अखिल धरा मण्डल स्थितिकुब्धय आस्ताभ्य स्वय मति विषम विषय जलाशयाशाय उपरराम इदिह वाव स जगदीपदीरीश्वरो चयाति निवेशितकर्मा ते कारो अखिल जगद्बन्ध ध्वंसन परानुभावस्य भगवत आदिपुरुषस्याङ्घ्रि युगलानवरत ध्यानानुभावेन परिरन्दित कषायसयो वदादोपि मान वर्तनो महता महीतलमनुषसास अद च दुहितरं प्रजापतेर्विश्वकर्मण उपये मे वर्गिष्मतिं नाम तस्यामो ह वाव आत्मजानात्म समान शील गुणकर्म रूप वीर्योदराधारान्दश भावयां बभूव कन्यां च यवीयसी मूर्जस्वतीं नाम आग्नीत्र इत्मजिह्व यज्ञबाहु महावीर हिरण्यरेतो कृतभृष्ट सवनमेधादिति वीदिहोत्रकवय इति सर्व एवाग्नि नामानः एतेषां हविर्महावीर सवन इति त्रय आषण्णूर्ध्वरेदस्सस्त आत्मविद्यायाम् अर्भभावधारभ्य कृतपरिचय पारमहंस्य मेवा श्रमम् अभजन् तस्मिन् हवा उपशमशीला परमर्षय सकलजीवनिकायावाशस्य भगवतो वासुदेवस्य पीतानां चरणभूत